श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 11 सर्गः। अग्रतः प्रययौ रामः सीता मध्ये सुमध्यमा पृष्ठतस्तु धनुष्पाणिः लक्ष्मणोऽनुजगामः। तौ पश्यमानौ विविधान् शैलप्रस्थान् वनानि च नदीश्च विविधा रम्याः जग्मतुः सीतया सह। सारसांश्च क्रवाकांश्च नदीपुलिनचारिणः सरांसि च सपद्मानि युक्तानि जलजैः खगैः। यूथबद्धांश्च पृषतान् मदोन्मत्तान् विषाणिनः महिषांश्च वराहांश्च नागांश्च द्रुमवैरिणः। ते गत्वा दूरमध्वानं लम्बमाने दिवाकरे ददृशुः सहितारम्यं तटाकं योजनायतम्। पद्मपुष्करसम्बाधं गजयूधैरलङ्कृतं सारसैर्हंसकादम्बैः सङ्कुलं जलचारिभिः। प्रसन्नसलिले रम्ये तस्मिन् सरसि शुश्रुवे गीतवादित्रनिर्घोषः न तु कश्चन दृश्यते। ततः कौतूहलाद्रामः लक्ष्मणश्च महाबलः मुनिं धर्मभृतं नाम प्रष्टुं समुपचक्रमे। इदमत्यद्भुतं श्रुत्वा सर्वेषां नो महामुने कौतूहलं महज्जातं किमिदं साधु कथ्यताम्। वक्तव्यं यदि चेद्विप्रा नातिगुह्यमपि प्रभो तेनैव मुक्तो धर्मात्मा राघवेण मुनिस्तदा प्रभवं सरसः कृत्स्नम् आख्यातुमुपचक्रमे। इदं पञ्चाप्सरो नाम तटाकं सार्वकालिकं निर्मितं तपसा राम मुनिना माण्डकर्णिना। सहितेऽपि तपस्तीव्रं माण्डकर्णिर्महामुनिः 10 वर्षसहस्राणि वायुभक्षो जलाश्रयः। ततः प्रव्यथिताः सर्वे देवाः साग्निपुरोगमाः अब्रुवन् वचनं सर्वे परस्परसमागताः। अस्माकं कस्यचित् स्थानं येष प्रार्थयते मुनिः इति संविघ्नमनसः सर्वे ते त्रिदिवौकसः। तत्र कर्तुं तपोविघ्नं देवैः सर्वैर्नियोजिताः प्रधानाप्सरसः 5 विद्युच्चलितवर्चसः। अप्सरोभिस्ततस्ताभिः
मुनिर्दृष्टपरावरः वीतो मदनवस्यत्वं सुराणां कार्यसिद्धये ताश्चैवाप्सरसः पञ्च मुनेः पत्नीत्वमागताः तटाके निर्मितं तासाम् अस्मिन्नन्तर्हितं गृहम् तथैवाप्सरसः पञ्च निवसन्त्यो यथा सुखम् रमयन्ति तपोयोगात् मुनिं यौवनमास्थितम् तासां संक्रीडमानानां येष वादित्रनिस्वनः श्रूयते भूषणोन्मिश्रः गीतशब्दो मनोहरः आश्चर्यमिति तस्यैतत् वचनं भावितात्मनः राघवः प्रतिजग्राह सह भ्रात्रा महायशाः एवं कथयमानस्य ददर्शाश्रममण्डलम् कुशचेरपरिक्षिप्तं ब्राह्म्या लक्ष्म्या समावृतम् प्रविश्य सह वैदेह्या लक्ष्मणेन च राघवः उवास मुनिभिः सर्वैः पूज्यमानो महायशाः तथा तस्मिन् स काकुत्स्थः श्रीमत्याश्रममण्डले उषित्वा तु सुखं तत्र पूज्यमानो महर्षिभिः जगाम चाश्रमान् तेषां पर्यायेण तपस्विनां येषामुषितवान् पूर्वं सकाशे समहास्त्रवित् क्वचित् परिदशान्मासान् एकं संवत्सरं क्वचिच्च चतुरो मासान् पञ्च षट्चापरान् क्वचित् अपरत्राधिकं मासात् अप्यर्थमधिकं क्वचित् त्रीन् मासान् अष्टमासांश्च राघवो न्यवसत् सुखम् तथा संवसतस्तस्य मुनीनामाश्रमेषु वै रमतश्चानुकूल्येन ययुः संवत्सरा दश परिवृत्य च धर्मज्ञः राघवः सह सीतया सुतीक्ष्णस्याश्रमं श्रीमान् पुनरेवाजगामः सतमाश्रममासाद्य मुनिभिः प्रतिपूजितः तत्रापि न्यवसद्रामः कञ्चित्कालम् अरिन्दमः अथाश्रमस्थो विनयात् कदाचित् तं महामुनिम् उपासीनः स काकुत्स्थः सुतीक्ष्णमिदमब्रवीत् अस्मिन्नरण्ये भगवान् अगस्त्यो मुनिसत्तमः वसतीति मया नित्यं कथाः कथयतां श्रुतम् न तु जानामि तं देशं वनस्यास्य महत्तया कुत्राश्रममिदं पुण्यं महर्षेस्तस्य धीमतः
प्रसादात् तत्र भवतः सानुजः सह सीतया अगस्त्यम् अभिगच्छेयम् अभिवादयितुं मुनिम्। मनोरथो महानेशः हृदि मे परिवर्तते यद्यहं तं मुनिवरं शुश्रूषेयमपि स्वयम्। इति रामस्य स मुनिः श्रुत्वा धर्मात्मनो वचः सुतीक्ष्णः प्रत्युवाचेदं प्रीतो दशरथात्मजम्। अहमप्येतदेव त्वां वक्तुकामः सलक्ष्मणम् अगस्त्यम् अभिगच्छेति सीतया सह राघवा। दिष्ट्यात्विदानीमर्थेऽस्मिन् स्वयमेव ब्रवीषि माम् अहमाख्यामि ते वत्स यत्रागस्त्यो महामुनिः। योजनान्याश्रमादस्मात् तथा चत्वारि वै ततः दक्षिणेन महान् श्रीमान् अगस्त्यभ्रातुराश्रमः। स्थलीप्राये वनोद्देशे पिप्पलीवनशोभिते बहुपुष्पफले रम्ये नानाशकुनिनादिते। पद्मिन्यो विविधास्तत्र प्रसन्नसलिलाः शिवाः हंसकारण्डवाकीर्णाः चक्रवाकोपशोभिताः। तत्रैकां रजनीं प्युष्य प्रभाते रामगम्यताम् दक्षिणां दिशमास्थाय वनषण्डस्य पार्श्वतः। तत्रागस्त्याश्रमपदम् गत्वा योजनमन्तरम् रमणीये वनोद्देशे बहुपादपसंवृते रंस्यते तत्र वैदेही लक्ष्मणश्च सह त्वया। स हि रम्यो वनोद्देशः बहुपादपसङ्कुलः। यदि बुद्धिः कृता द्रष्टुम् अगस्त्यं तं महामुनिम् अद्यैव गमने बुद्धिं रोचयस्व महायशः। इति रामो मुनेः श्रुत्वा सह भ्रात्राभिवाद्य च प्रतस्थेऽगस्त्यमुद्दिश्य सानुजः सह सीतया। पश्यन् वनानि रम्याणि पर्वतांश्चाभ्रसन्निभान् सरांसि सरितश्चैव पथि मार्गवशानुगाः। सुतीक्ष्णेनोपदिष्टेन गत्वा तेन पथा सुखम् इदं परमसंहृष्टः वाक्यं लक्ष्मणमब्रवीत्। एतदेवाश्रमपदं नूनं तस्य महात्मनः अगस्त्यस्य मुनेर्भ्रातुः दृश्यते पुण्यकर्मणः। यथा हि मे वनस्यास्य ज्ञाताः पथि सहस्रशः सन्नताः फलभारेण पुष्पभारेण च द्रुमाः।
पिपलीनाञ्च पक्वानां वनादस्मादुपागतः गन्धोऽयं पवनोक्षिप्तः सहसा कटुकोदयः तत्र तत्र च दृश्यन्ते संक्षिप्ताः काष्ठसञ्चयाः लूनाश्च पथि दृश्यन्ते दर्भा वैडूर्यवर्चसः एतच्च वनमध्यस्थं कृष्णाभ्रशिखरोपमं पावकस्याश्रमस्थस्य धूमाग्रं सम्प्रदृश्यते विविक्तेषु च तीरेषु कृतस्नानाद्विजातयः पुष्पोपहारं कुर्वन्ति कुसुमैः स्वयमार्जितैः तत् सुतीक्ष्णस्य वचनं यथा सौम्यमया श्रुतम् अगस्त्यस्याश्रमो भ्रातुः नूनमेष भविष्यति निगृह्य तपसा मृत्युं लोकानां हितकाम्यया यस्य भ्रात्रा कृतेयं दिक् शरण्या पुण्यकर्मणा इहैकदा किल क्रूरः वातापिरपि चेल्वलः भ्रातरौ सहितावास्तां ब्राह्मणघ्नौ महासुरौ धारयन् ब्राह्मणं रूपम् इल्वलः संस्कृतं वदन् आमन्त्रयति विप्रान् स्म श्राद्धमुद्दिश्य निर्घृणः भ्रातरं संस्कृतं कृत्वा ततस्तं मेषरूपिणं तान् द्विजान् भोजयामास श्राद्धदृष्टेन कर्मणा ततो भुक्तवतां तेषां विप्राणामिल्वलोऽब्रवीत् वातापे निष्क्रमस्वेति स्वरेण महता वदन् ततो भ्रातुर्वच श्रुत्वा वातापिर्मेषवन्नदन् भित्वा भित्वा शरीराणि ब्राह्मणानां विनिष्पतत् ब्राह्मणानां सहस्राणि तैरेवं कामरूपिभिः विनाशितानि संहत्य नित्यशः पिशिताशनैः अगस्त्येन तदा देवैः प्रार्थितेन महर्षिणा अनुभूय किल श्राद्धे भक्षितः स महासुरः ततः सम्पन्नमित्युक्त्वा दत्त्वा हस्तोदकं ततः भ्रातरं निष्क्रमस्वेति चेल्वलः सोऽभ्यभाषत सतं तथा भाषमाणं भ्रातरं विप्रघातिनम् अब्रवीत् प्रहसन् धीमान् अगस्त्यो मुनिसत्तमः कुतो निष्क्रमितुं शक्तिः मया जीर्णस्य रक्षसः भ्रातुस्ते मेषरूपस्य गतस्य यमसादनम् अथ तस्य वच श्रुत्वा भ्रातुर्निधनसंश्रयम् प्रदर्शयितुमारेभे मुनिं
क्रोधान्निशाचरः सोऽभिद्रवन्मुनिश्रेष्ठम् मुनिना दीप्ततेजसा चक्षुषानलकल्पेन निर्दग्धो निधनं गतः तस्यायमाश्रमो भ्रातुः तटाकवनशोभितः विप्रानुकम्पया येन कर्मेदं दुष्करं कृतम् एवं कथयमानस्य तस्य सौमित्रिणा सह रामस्यास्तङ्गतः सूर्यः सन्ध्याकालोऽभ्यवर्तत उपास्य पश्चिमां सन्ध्यां सह भ्रात्रा यथाविधि प्रविवेशाश्रमपदं तं ऋषिं सोऽभ्यवादयत् सम्यक् प्रतिगृहीतश्च मुनिना तेन राघवः न्यवसत् तां निशामेकां प्रास्य मूलफलानि च तस्यां रात्र्यां व्यतीतायां विमले सूर्यमण्डले भ्रातरं तमगस्त्यस्य ह्यामन्त्रयत राघवः अभिवादये त्वां भगवन् सुखमध्युषितो निशाम् आमन्त्रये त्वां गच्छामि गुरुं ते द्रष्टुमग्रजम् गम्यतामिति तेनोक्तः जगाम रघुनन्दनः यथोद्दिष्टेन मार्गेण वनं तच्चावलोकयन् नीवारान् पनसान् तालान् तिमिशान् वञ्जुलान् धवान् चिरिबिल्वान् मधुकांश्च बिल्वानपि च तिन्दुकान् पुष्पितान् पुष्पिताग्राभिः लताभिरनुवेष्टितान् ददर्श रामः शतशः तत्र कान्तारपादपान् हस्तिहस्तैर्विमृदितान् वानरैरुपशोभितान् मत्तैः शकुनिसङ्घैश्च शतशश्च प्रणादितान् ततोऽब्रवीत् समीपस्थं रामो राजीवलोचनः पृष्ठतोऽनुगतं वीरं लक्ष्मणं लक्ष्मीवर्धनम् स्निग्धपत्रा यथा वृक्षाः यथा शान्तमृगद्विजाः आश्रमो नातिदूरस्थः महर्षेर्भावितात्मनः अगस्त्य इति विख्यातः लोके स्वेनैव कर्मणा आश्रमो दृश्यते तस्य परिश्रान्तश्रमापहः प्राज्य धूमाकुलवनः चीरमाला परिष्कृतः प्रशान्तमृगयोधश्च नानाशकुनिनादितः तस्येदमाश्रमपदम् प्रभावाद्यस्य राक्षसैः दिगियं दक्षिणात्रासात् दृश्यते नोपभुज्यते यदा प्रभृति चाक्रान्ता
दिगियं पुण्यकर्मणा तदा प्रभृति निर्वैराः प्रशान्ता रजनीचराः नाम्ना चेयं भगवतः दक्षिणादिक्प्रदक्षिणा प्रथिता त्रिषु लोकेषु दुर्धर्षा क्रूरकर्मभिः मार्गं निरोद्धुं निरतः भास्करस्याचलोत्तमः निदेशं पालयन् यस्य विन्ध्यशैलो न वर्धते अयं दीर्घायुषस्तस्य लोके विश्रुतकर्मणः अगस्त्यस्याश्रमः श्रीमान् विनीतजनसेवितः एष लोकार्चितः साधुः हिते नित्यरतः सताम् अस्मानभिगतानेषः श्रेयसा योजयिष्यति आराधयिष्याम्यत्राहम् अगस्त्यं तं महामुनिम् शेषञ्च वनवासस्य सौम्य वत्स्याम्यहं प्रभो अत्र देवाः सगन्धर्वाः सिद्धाश्च परमर्षयः अगस्त्यं नियताहारं सततं पर्युपासते नात्र जीवेन्मृषावादी क्रूरो वा यदि वा शठः नृशंसः कामवृत्तो वा मुनिरेष तथाविधः अत्र देवाश्च यक्षाश्च नागाश्च पतगैः सह वसन्ति नियताहाराः धर्ममाराधयिष्णवः अत्र सिद्धा महात्मानः विमानैः सूर्यसन्निभैः त्यक्तदेहानवैर्देहैः स्वर्याताः परमर्षयः यक्षत्वम् अमरत्वं च राज्यानि विविधानि च अत्र देवाः प्रयच्छन्ति भूतैराराधिताः शुभैः आगतास्माश्रमपदं सौमित्रे प्रविशाग्रतः निवेदयेह मां प्राप्तं ऋषये सीतया सह इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 11 सर्गः।